नमो भगवते वासुदेवाय सान्द्रानन्दावबोधात्मकम् अनुपमिदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाक्ति साक्षात् गुरुभवनपुरे हन्तभाग्यं जनानां नम्राणां सन्निधत्ते सततमपि पुरैस्तैरनभ्यर्थितानपि अर्थान् कामानजस्रं दिदर्शे परमानन्द सान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रं तं चक्रवाडे द्रुममभिलषति व्यर्थम् अर्तिव्रजोऽयं सूर्यस्पर्धिकिरीटमूर्धतिलगत् प्रोद्भासि फालान्धरं कारुण्याकुलनेत्रमात्रहसिदोल्लासं सुनासापुडं गण्ड्योदन्मकराभकुण्डलयुगं कण्डोज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यकारबल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्गणोत्तममहारत्नाङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गतगदा बङ्गारि पङ्गेरुहां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदामूर्ते तवार्तिच्छिदम् पडन्तो नामानि प्रमदपरसिन्धौ निपतिताः स्मरन्तो रूपं ते परद कथयन्तो गुणकथाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमभिजते पूजनविधौ भवन्मूर्त्यालोके नयनमदते पादतुलसी परिक्राणे क्राणं श्रवणमभिदे चारुचरिते श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द दशकं 42 शकटासुरवधम् कदाभिजन्मक्षद्दिने तव प्रभो निमन्त्रितज्ञादिवधूमहीसुराः महानसत्वां तविदे निधाय सा महानसादौ व्यवृते व्रजेश्वरी तदो भवत्राणनियुक्तबालकप्रभीतिसंक्रन्दन सङ्कुलारवैः विमिश्रमश्राविभवत्समीपदः परिस्फुटद्दारुचडच्चडारवः तदास्तदा कर्णसम्भ्रमश्रम प्रगम्बिवक्षोच भराव्रजाङ्गनाः भवन्दं मन्दर्ददृशुः समन्ददः विनिष्पददारुणदारुमध्यगं शिरोरको किमभूदिद्रुतं प्रदाव्यनन्द पशुपाश्च भूसुराः भवन्दमालोक्य यशोदया धृतं समाश्वसन्नश्रुजजार्द्ररोजनाः कस्तोऽनुकस्तस्तुद एष विस्मयो विसङ्गडं यच्च कडं विपाटितं न कारणं किञ्चिदिहेति ते स्थिताः स्वनासिका दत्तकरात्वदीक्षकाः कुमारस्यास्य पयोदरार्धिनः प्ररोर्दने लोलपदाम्बुजाहदं मया दृष्टमनो विपर्यगात् इतीशते पालकबालगा जगुः भिया तदा किञ्चिददादजानतामिदं कुमारकाणमतिदुर्घटं वजक भवत्प्रभावा विदुरैरिरीतिदं मनागिवाशङ्क्य दृशपूदनैः प्रबालताम्रं किमिदं पदं क्षतं सरोजरम्यौनुकरौ विरोजितौ इति प्रसर्पत्करुणातरङ्गिताः त्वदङ्गमापस्पृशरुङ्गजाजनाः अये सुदं देहि जगत्पदे कृपातरङ्गपादात् परिपादमद्य मे इति स्म सङ्गृह्य पिता त्वदङ्गकं मुहुर्मुहुः श्लिष्यति जातकण्डकः अनोनिलीन किल हन्तुमागतः सुरारिरेवं भवदाभिहिंसितः रजोभिनो दृष्टममुष्य तत्कदं सशुद्धः सत्त्वे त्वयि लीनवान् ध्रुवम् प्रपूजितैस्तत्र ततो द्विजातिभिः विशेषदोलम्बितमङ्गलाशिषः प्रजं निजैर्बाल्यरसैर्विमोहयन् मरुत्पुराधीशरुजां जहीहि मे श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।